ॐ वृषभोऽश्वरूपः छन्दोभ्योऽध्यमृता सोमेन्द्रो मेधया स्तुनोतु अमृतस्य देवधायो भूयासम् शरीरं मे विचर्जनम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविष्णुवम् ब्रह्मणा घोषोऽसि मेधया विहितः श्रुतं मे गोपाय ॐ शान्तिः शान्तिः शान्तिः। श्री भगवान पांडुरंग परमात्मा श्री ज्ञानोबराय जगत गुरु तुकाराम महाराज शांति ब्रह्म एकनाथ महाराज आदि गुरु श्री शंकराचार्य इत्यादि सब संतों के अलौकिक अयतों की अकारण करुणा से कृपा से ब्रह्म सूत्रस्य यह अस्माकं विचारः प्रचलन अस्ति। तत्र शैत्यमार्गे तत्र तृतीयाध्यायस्य तृतीयपादस्य सप्तदश अधिकरणम् आदाय अद्य विचारं करिष्यामः। एतस्य अधिकरणस्य नाम वर्तते गतेरर्थवत्वाधिकरणम्। किमधिकरणम्? गतेरर्थवत्वाधिकरणम्। अत्र पुण्यपापादिकम् एव विषयीकृत्य प्रश्नश्च उत्तरञ्च विद्यते। तर्हि आदौ एतस्य अधिकरणस्य वयम् अधिकरणसारं पश्यामः। तर्हि पश्यन्तु, उपास्ति बोधयोर्मार्गः समो यद्वा व्यवस्थितः सम एवोत्तरो मार्गो एतयोः कर्महानवत्। इदानीम् एतस्य श्लोकस्य अर्थं पश्यन्तु। अत्र सन्देहः अस्ति, उपास्ति बोधयोः मार्गः समः अस्ति अथवा भिन्नः भिन्नः। उपास्तेः मार्गः अथ च ज्ञानस्य मार्गः, उभयोः मार्गः समानः अस्ति अथवा उपासनायाः मार्गः भिन्नः, ज्ञानस्य च मार्गः भिन्नः, व्यवस्थितः अर्थात् भिन्न भिन्न। तर्हि पूर्वपक्षी एतत् संदेहे जाते वदति, उभयोः एतयोः समः एव मार्गः। कः सः उत्तरः? लिखितं पश्यन्तु तत्र पश्यामित्थमुक्त्वा गच्छामि अनुपश्यतु। अरे एतयोः मार्गः समः, कः? उत्तरः समः एव, स च उत्तरः मार्गः। उपासनायाः अपि सः एव मार्गः, ज्ञानस्य अपि सः एव मार्गः इति। कथम्? अत्र दृष्टान्तः कः? तर्हि वदति कर्महानवत्। यथा उपासनायाः कर्मणः अत्रैव मृत्योः प्रागेव नाशः भवति, तद्वत् ज्ञानस्य अपि कर्मणः
मृत्यु प्रागेव अत्रैव नाशः भवति तद्वत् एतयोः मार्गः अपि यथा उभयोः कर्म नाशः समानः तद्वत् उभयोः मार्गः अपि समानः। ख्यातम्? चलते तर्हि पूर्वपक्षी एतत् शङ्कते तस्य उत्तरं ग्रन्थकारः सिद्धान्ती ददाति। देशान्तरफलप्राप्त्यै युक्तो मार्ग उपास्तिषु देशान्तरफलप्राप्त्यै युक्तो मार्ग उपास्तिषु आरोग्यवत् बोधफलम् तेन मार्गो व्यवस्थितः आरोग्यवत् बोधफलम् तेन मार्गो व्यवस्थितः। वदन्ति उपास्तिषु देशांतर फल प्राप्ति मार्गः युक्तः। उपासनासु उपास्ते अर्थात उपासना उपासनासु देशांतरे देशांतरम अर्थात अन्यः देशः देशांतरः तर अन्य देशांतरम एव फलम ते देशांतर फलम अर्थात ब्रह्मादि लोक देशांतरम तदेव फलम तस्य प्राप्तौ अर्थात ब्रह्मादि देशांतरस्य ब्रह्मादि लोकस्य प्राप्तौ उपासनासु मार्गः उचितः युक्तः योग्यः अस्ति परन्तु आरोग्यवत् बोधफलं ज्ञानं वर्तते। यथा आरोग्यम् इति औषधस्य फलं तद्वत् अत्रैव तत् लभ्यते। यथा गुटिकां खादित्वा आरोग्य प्राप्त्यर्थं कुत्रचित् गमनं नापेक्षते तत्र मार्गस्य अपेक्षा न भवति तद्वत् एव बोधस्य फले अपि मार्गस्य अपेक्षा नास्ति तेन तस्मात् कारणात् मार्गः व्यवस्थितः। उभयोः मार्गः व्यवस्थायुक्तः पृथक् पृथक् तत्र मार्गस्य अपेक्षा तत्र मार्गस्य अपेक्षा नास्ति इति एतस्य उत्तरम्। इदानीं भाष्यं पश्यन्तु। क्वचित् पुण्यपापहान सन्निधौ देवयानपान्था श्रूयते क्वचित् न। वदन्ति क्वचित् पुण्यपापहान सन्निधौ यत्र यत्र पुण्यपापस्य हानं उच्यते तत्र यतोहि कुत्र कुत्र उत्थापयतु एतम् अरे उत्थापयतु अरे भवन्तं नहीं श्रीकान्तं वदामि अहम्। क्वचित् पुण्यपाप सन्निधौ यतोहि उभयस्थलेषु पुण्य पाप हानिः श्रूयते। यथा ज्ञान प्रतिपादन स्थले अथ च उपासना प्रतिपादन स्थले उभयत्र अपि पुण्य पापस्य हानिः नाशः श्रूयते। यथा उपासना स्थले पुण्य पापस्य हानिः कुत्र श्रूयते? तदेव मिथ्यं वदेव वदन्तु किमपि प्रमाणं सतां स्यात्। तृणाग्निमेळे तदेव तृणाग्निमेळे समरजाले तर्हि इत्थमेव अत्र पापं केवलम् उपासना स्थले पापमेव नश्यति इति दृश्यते किन्तु भगवत् प्राप्ति विरोधी यत् पुण्यं वर्तते
तद अपि तत्र नश्यति इति श्रुत्यनुरोधात् अस्माभिः स्वीकर्तव्यम्। तर्हि उभयोः हानिः तत्र श्रूयते। क्वचित् पुण्य पाप सन्निधौ किं श्रूयते? देवयान मार्गस्य श्रवणं भवति। क्वचित् च न श्रूयते, देव मार्गस्य श्रवणं न भवति। यतो ज्ञान प्रतिपादन स्थले देवयान मार्गस्य श्रवणं न भवति, किन्तु तत्र पुण्य पापस्य हानिः तु श्रूयते। तर्हि तत्र सन्देहः भवति, तत्र संशयः। ख्यायते अहं किं वदामि? अथवा मराठ्यां वदामि वा हिन्द्यां वा? तत्र सन्देहः संशयः अयं कः किं हान विशेषेण इव देवयानः पन्था सन्निपतेत् उत विभागेन क्वचित् सन्निपतेत् क्वचित् न। किमुक्तं? हान विशेषेण। हान विशेषण अर्थात त्याग विशेष द्वारा। हान अविशेषेण, विशेषण नहीं, अविशेषण। हान सामान्येन। यत्र उभयत्र ज्ञान प्रतिपादन स्थले उपासना प्रतिपादन स्थले च उभयत्रापि पुण्य पापयोः हानं समानं। तर्हि हान अविशेष, हानस्य अविशेषात् अविशेषेण नहीं, अविशेषण हान अव अव हानौ, ठीक है। हानौ अविशेषण, हानौ चले हानौ अर्थात त्यागे अविशेषेण सामान्येन देवयानः पंथाः सन्निपतेत्। अर्थात यत्र यत्र हानं तत्र तत्र देवयानः पंथाः इति प्राप्येत उत विभागेन क्वचित् सन्निपतेत् क्वचित् न। क्वचित् देवयान पंथा सम्यक्तया प्राप्नुयात् क्वचित् च न प्राप्नुयात् इति। कथम् अस्ति? कदा तस्य उत्तरं पूर्वपक्षी तत्र स्वमतम् आदौ वक्ति। यथा तावद् हानौ अविशेषेण उपायनानुवृत्तिः उक्ता एवं देवयानानुवृत्तिरपि भवितुम् अर्हति इति अस्यां प्राप्तौ आचक्ष्महे। यथा तावद् हाना विशेषेण, यथा अर्थात जैसे, तेन प्रकारेण आदौ तावत्, आदौ हानौ अविशेषेण, हानौ सामान्यतया, अविशेषण अर्थात सामान्यतया उपायनानुवृत्तिः उक्ता। उपायनस्य अनुवृत्तिः अनुवर्तनं। यत्र हानं भवति तत्र उपायनं भवति, यत्र यत्र हानं तत्र तत्र उपायनं। हानं यदि श्रूयते चेत् तत्र उपायनस्य ग्रहणं क्रियते एव। यथा अनुवृत्ति उक्ता एवं देवयानानुवृत्तिः अपि भवितुम् अर्हति। इत्थमेव देवयानस्य अपि अनुवृत्तिः अनुसरणम् अनुवर्तनं भवितुम् अर्हति। भवितुम् अर्हति अर्थात भवितुम् योग्यः अस्ति, योग्यः अस्ति इति अस्यां प्राप्तौ। इति अस्याम् आशंकायाम् अथवा इति पूर्वपक्षस्य मत प्राप्ति अथवा अनुवृत्तौ प्राप्तौ देवयान मार्गस्य अनुवृत्ति भवति इति अनुवृत्तौ प्राप्तौ आचक्ष्महे सिद्धांत वयं सिद्धांतिनः आचक्ष्महे। वयं सिद्धांतिनः वदामः किं परिपश्यन्तु। गतेरर्थवत्वम् उभयथा
अन्यथा हि विरोधः गतेरर्थवत्वम् उभयथान्यथा हि विरोधः किमुक्तम् गतेः अर्थवत्वम् अर्थात देवयानस्य पथः देवयानस्य मार्गस्य अर्थवत्वम् अस्ति सार्थकत्वम् अस्ति प्रयोजनवत्वम् अस्ति यतोहि देवयान मार्गः प्रयोजनवान् यत् देवयानेन मार्गेण कश्चन गच्छति तो बृहत्तरीं ब्रह्मलोकात्मकं प्रयोजनं प्राप्नोति अतः देवयान मार्गः कथं प्रयोजनवान् फलवान् इत्यर्थः अन्यथा हि विरोधः यदि फलं न स्यात् तदा तस्य विरोधः भवितुमर्हति पश्यन्तु इदानीं सिद्धान्ती किम् उत्तरं ददाति भाष्यं गतेः अर्थात् देवयानस्य पथः अर्थवत्वम् उभयथा विभागेन भवितुमर्हति सार्थकत्वम् उभयथा उभय प्रकारेण विभागद्वारा देवयान मार्गस्य सार्थकत्वं भवितुमर्हति क्वचित् अर्थवती गतिः क्वचित् न इति न अविशेषेणं कुत्र कुत्रचित् गतिः सार्थिका कुत्रचित् गतिः निरर्थिका इति सामान्यतया भवितुं नार्हति यतोहि उक्तम् अत्रापि गमनं किन्तु अत्र सार्थिका नास्ति अत्रापि गमनम् अत्र गतिः सार्थिका इत्थं न सम्भवति यदि गतिः अस्ति चेत् सा सार्थिका एव निरर्थिका गतिः न सम्भवति अन्यथा अन्य प्रकारेण हि अविशेषेण एव एतस्यां गतौ अविशेषण अर्थात सामान्य रूपेण अस्यां गतौ अंगीक्रियमाणायां विरोधः स्यात् एतस्यां गतौ स्वीकृतायां कहते ना अर्थात इस गति का स्वीकार करने पर विरोध स्यात् अविशेषण अर्थात सामान्य रीत्या समानतया गतौ स्वीक्रियम् अंगीक्रियमाणायां कुत्रचित् सार्थक्यं भवति कुत्रचित् निरर्थकं भवति इति कृत्या स्वीकृते सति विरोधः भवति न तु सामान्यतया न भविष्यति पुण्यपापे विधूय निरञ्जनः परमं साम्यमुपैति पुण्यपापे पुण्यं च पापं च विधूय नाशयित्वा त्यक्त्वा आञ्जनरहितः सन् लेपरहितः सन् साधकं परमं सर्वोत्कृष्टं समतां साम्यम् उपैति प्राप्नोति इति अस्यां श्रुतौ देशान्तर प्रापणी गतिर्विरुध्येत कस्य गते विरोधः स्यात् देशान्तर प्रापणी गति क्या देशान्तरं प्राप्नोति तादृशी गति विरुध्येत ततः कथं हि निरञ्जनः अगन्ता देशान्तरं गच्छेत् निरञ्जनः अगन्ता अंजनरहितः गमनरहितः पुरुषः कथं देशान्तरं गच्छेत् अन्यं देशं कथं गन्तुं शक्नुयात् अतएव गन्तव्यं च परमं साम्यं न देशान्तर प्राप्त्या यत्तम् इति अनर्थक्यम् एव अत्र गतेर्मन्यामहे गन्तव्यं च परमं साम्यम् अर्थात प्राप्तव्यं किं वर्तते परमं साम्यम् एव अस्माकं प्राप्तव्यं न देशान्तरं प्राप्त्या यत्तं तत् परमं साम्यं देशान्तर प्राप्त्याधीनं नास्ति अर्थात अरे शयनं न कुर्यात् यदि देशान्तरं गच्छामः
तदा एव परमं साम्यं सादृश्यं प्राप्यते इति न देशांतर प्राप्तेर्हीनं परमं सादृश्यं नास्ति तर्हि परमं सादृश्यं तु अन्याधीनं ज्ञानाधीनं अज्ञानहानाधीनं न तो देशांतर प्रत्यधीनम एव अत्र गतेर मन्यामहे, है ना। अत्र गतेर अनर्थक्यमेव अत्र गतेर मन्यामहे, अत्र ज्ञाने परम साम्य प्राप्तौ गते अनर्थक्यम अस्ति इति वयम मन्यामहे, हम लोग मानते हैं। उपपन्नस्तल लक्षणार्थोपलब्धेर्लोकवत्, उपपन्नस्तल लक्षणार्थोपलब्धेर्लोकवत् किं वदन्ति तत्तल लोपपन्नः देवयानस्य उभयथा अभावः। उपपन्नः युक्तः सिद्धः अर्थात देवयानस्य ज्ञाने उपासनायां च उभयथा उभय प्रकारेण अभावः अस्ति। एक प्रकारेण सार्थक्यम् अस्ति देवयान उपासनायां देवयान पथा सार्थकः ज्ञाने च अनर्थकः, अतः उभय प्रकारेण देवयान पथा पथः अभावः उपपन्नः युक्तः अस्ति। कथं तल्लक्षणार्थोपलब्धे तस्य लक्षणस्य अर्थस्य ज्ञानात् उपलब्धि अर्थात ज्ञानम तस्य लक्षणस्य अर्थस्य उपलब्धेः प्रत्यभिज्ञानात् श्रुतिषु अयम् उभयथा अभावः युक्तियुक्तः अस्ति। कथं परन्तु लोकवच्च यथा लोके सेतुवासिनां गंगा प्राप्ति मार्गो अपेक्षितः न गंगा स्थानानां। यदा कदाचित् सेतुवासी अर्थात भिन्न देशे ये जनाः सन्ति तेषां कृते गंगां प्राप्तुं मार्गः अपेक्षितः, अत एव रेल किं लोहपथगामिन्याः वयम् आरक्षणं निष्कास्य तत्र गमनं कुर्मः, तर्हि तत्र मार्गः अपेक्षितः। किन्तु इदानीं कुंभप्रदेशे प्रयागराजे तत्रैव निवसन्तः सन्ति, ते मार्गस्य किमर्थम् अन्वेषणं करिष्यन्ति, ते तत्र सन्ति एव। तद्वत् एव यत्र एतस्य अपि ये अज्ञानहानात् अत्रैव यदि परमं साम्यं प्राप्नोति तत्र मार्गस्य का अपेक्षा। हाँ, स्वर्गादेः अथवा ब्रह्मलोकस्य प्राप्तौ मार्गः अपेक्षितः। उपपन्नश्चायम् उभयथा अभावः अयम् उभय प्रकारेण अभावः उपपन्नः अर्थात सिद्धः। अर्थात क्वचित अर्थवती गतिः क्वचित न इति उभय प्रकारेण अभावः उपपन्नः इति संभवति। तल्लक्षणार्थोपलब्धे तस्य यदि क्वचित् गति अर्थवती यत्र अपेक्षिता एव नैव तत्र किं गति स्वीक्रियते। तल्लक्षणार्थोपलब्धेः तस्य लक्षणस्य अर्थस्य उपलब्धेः ज्ञानात् ज्ञायते हैं। अब महोदय हम संस्कृतेन वदामि ज्ञायते, चलो तो अद्य लीलां कुर्मः। गति कारणभूतः हि अर्थः, गति अर्थात गमनं तस्य कारणरूपः अर्थः पर्यंक विद्यादिषु सगुणेषु उपासनेषु उपलभ्यते। गतेः कारणरूपः यदि गति प्रयोजनात्मकः गतिः कारणं यस्य तादृश अर्थः पर्यंक विद्यासु सगुणेषु उपासनेषु उपलभ्यते। यदि तत्र लोकादीनां प्राप्तिर्भवति तदेव स एव अर्थः, तदेव प्रयोजनं। तत्र हि पर्यंकारोहणं पर्यंकस्थेन ब्रह्मणा संवदनं, तत्र पर्यंक उपरि स्थितिः पुनः पर्यंकस्थ
ब्रह्मणा सह संवाद विशिष्ट गंधादि प्राप्ति तत्र गत्वा विशिष्ट गंधादि प्राप्तिर्भवति इति एवं आदि बहु देशांतर प्राप्त्या यत्तं फलं श्रूयते। तत्र पर्यंक अर्थात् ब्रह्मलोके यदि लोके गच्छति तर्हि तत्र देशांतर प्राप्त्यधीनं देशांतरस्य अन्यस्य देशस्य प्राप्तेः आयत्तम् अधीनं बहु फलं श्रूयते, बहु फलं तत्र लभ्यते। अतः तत्र अर्थवती गति, तत्र गति सार्थिका, तत्र गमनं सार्थकम्। यत्र गमनस्य फलमेव न लभ्यते गत्वा तत्र गतिः निरर्थिका, गमनं निरर्थकम्। न हि सम्यक् दर्शने तल्लक्षणार्थोपलब्धिः हि अर्थात् यस्मात् कारणात् यतो ही यतो अर्थात क्या थे ना ये तो हाँ विद्वान शासन चल यतो ही सम्यक दर्शने अर्थात यथार्थ ज्ञाने सति तल्लक्षणार्थोपलब्धि सम्यक ज्ञान लक्षणार्थस्य उपलब्धिर न अस्ति, गमन द्वारा नास्ति। नहीं आत्मैकत्वदर्शिनां आत्मकामानां आणि आप्तकामानां इहैव दग्धाशेषबीजानां आरब्ध भोग कर्माशय क्षपण व्यतिरेकेण अभिक्षितव्यं किंचिद अस्ति। तत्र अनर्थिका गति किं वदन्ति हि यस्मात् कारणात् आत्मैकत्वदर्शिनां केषाम् अर्थात आत्मैकत्व आत्मा जीव ब्रह्म जीवश्च ब्रह्म च उभयोः ऐक्यमस्ति इति साक्षात्कारिणाम् अथवा आत्मैक्य ज्ञानिनां जीव और ब्रह्मैक्य ज्ञानिनाम् आप्तकामानां आप्ताः प्राप्ता कामाः ये शान्ते आप्तकामाः अर्थात कामना रहितानाम् इत्यर्थः अन्यष्कामानाम् उत्तमम् सर्वे भवन्तः वदन्तु अहं शृणोमि हार्दनास्य संस्कृतम् आगच्छति आप्तकामानां यैव अस्मिन् लोके एव अस्मिन् देहे एव यैव अर्थात अस्मिन् देहे एव दग्धाशेष क्लेश बीजानां क्लेश बीजानि दग्धानि अशेषानि क्लेश बीजानि येषान् ते दग्धाशेष क्लेश बीजा ज्वलित क्लेश बीजा येषां क्लेश बीजा दग्धा ज्वलिता भस्मीभूता तेषाम् आरब्ध भोग कर्माशय क्षपण व्यतिरेकेन अर्थात प्रारब्ध भोगस्य प्रारब्ध भोग से कारणभूतम यह कर्माशयः तस्य नाश अत्यव्य भिन्नम किमपि अपेक्षितव्यं नास्ति, कस्यापि अपेक्षां ते न कुर्वन्ति, किमपि ते न नापेक्षेयुः नापेक्षेरन् आत्मनेपदे अतएव नापेक्षेरन् तेषां कृते अपेक्षा अपेक्षितव्यम् अपेक्षा विषयभूतं किंचिदपि नास्ति, किंचित् नास्ति, ते अपेक्षां न कुर्वन्ति अत्र अतः तत्र गतिः अनर्थिका। यस्य अपेक्षा स्यात् स तस्य अटनं कुर्यात्, यस्य कुत्रापि अपेक्षा एव नास्ति किमर्थम् अटनं करिष्यति? यः किञ्चित् धनं न ईयते स किमर्थं ग्रामे ग्रामे प्रत्येकस्य गृहं गृहं गमिष्यति? यः धनम् अपेक्षते स अत्र गत्वा अत्र कार्यं कृत्वा किञ्चित् रूप्यकं मिलिष्यति, नो चेत् किमर्थम्? अपेक्षा रहितश्चेत् लोकवच्च एष विभागो द्रष्टव्यः। लोके
लोकवत् लोके यथा विभागः तद्वदेव अत्र विभागः द्रष्टव्यः। लोके कथं विभागः यथा लोके दृष्टान्तं वदन्ति यथा लोके ग्राम प्राप्तौ देशान् प्राप्तौ यथा लोके ग्राम प्राप्तौ देशान्तर प्रापणः पंथा अपेक्षते। यथा लोके ग्रामस्य प्राप्त्यर्थं देशान्तर प्रापणार्थात् देशान्तर प्रापकः तत्र लिखितुं शक्नोति प्रापणः प्रापकः देशान्तरस्य प्राप्तिर्भवति अनेन इति देशान्तर प्रापणः प्रापकः मार्गः अपेक्षते अपेक्षां कुर्वन्ति लोके। न आरोग्य प्राप्तौ स्वस्य आरोग्यं प्राप्तौ मार्ग कुत्र अस्ति मार्गः येन मार्गेण गत्वा अहं निरोगी भवामि इति मार्ग वयं वदामः इतः गच्छतु तथा मार्गः लभ्यते तथा अग्रे मार्गः नास्ति हनुमान् अस्ति अग्रे तथैव तर्हि न आरोग्य प्राप्तौ पथः पंथा अपेक्षते एवं एवमेव अत्रापि ज्ञानस्थले अपि व्ययम् अत्र कुत्रापि गमनस्य अपेक्षा नास्ति अतः पन्थापि नापेक्षते। भूयश्चैनं विभागं चतुर्थाध्याये विपुणतरम् उपपादयिष्यामः। भूयश्च पुनश्च एनं विभागं चतुर्थाध्याय निपुणतरम् अतीव श्रेष्ठम् उपादयिष्यामः उपपादनं करिष्यामः एतस्य उपायस्य इति एतावता एतस्य अधिकरणस्य समाप्तिः अभूत्। तर्हि अत्रैव ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णमेवावशिष्यते।